रसगंगाधरानुसारेण द्वितीयं मतं भट्टनायकस्य वर्तते। एतस्य मते भोजकत्व व्यापारेण भुज्यमानः रत्यादिः स्थायी भावः रसः उच्यते, अथवा रत्यादि स्थायी रूपस्य भावस्य भोगः रसः अस्ति। अत्र भोग पदार्थः अस्ति सुखाकार रूपेण परिणता या वर्तते बुद्धिः, सुखाकार रूपेण परिणतं यत् वर्तते अंतःकरणम्, तस्य चैतन्ये प्रतिबिंबः भोगः वर्तते। भोग शब्दस्य प्रयोगः सांख्य दर्शने लभ्यते। पुरुषस्य भोगार्थं प्रकृतिः सृष्टिं करोति, तत्तदाकार रूपेण परिणमते। भट्टनायक मते भोजकत्व व्यापारः कल्पितः, रसस्य भोगः उक्तः। भोगः यः शब्दः स सांख्य दर्शनेन संबद्धः। अतः केचन वदन्ति यत् भट्टनायकस्य मतं सांख्य दर्शनम् अवलंबते, किंतु रसचंद्रिकाकारेण उक्तम यत् पंडितराजेन भट्टनायकस्य रसस्वरूपं यत् निरूपितं तत्र वेदान्तस्यापि छाया वर्तते। किंच मीमांसक मत प्रवेशोपि वक्तुं शक्यते, किंतु भोग शब्द प्रयोगेण सांख्य दर्शनस्य अनुयायिता भट्टनायक मते प्रतीयते। भोगो नाम अत्र साक्षात्कारः वर्तते। तेन साक्षात्कारेण स साक्षात्कारः कः अस्ति तर्हि तस्य लक्षणं प्रोक्तं निजचित् स्वभाव निर्वृत्ति विश्रांति लक्षणेन। निजः सहृदयस्य यः आत्मा वर्तते स चित् स्वभावः चैतन्य स्वभावः अस्ति, स्वयं प्रकाशः वर्तते। एवं निर्वृत्ति रूपः आनंद रूपः वर्तते। तत्र निर्वृतौ आनंदे विश्रांति ही या वर्तते
अवस्थानं या वर्तते सा एव विश्रान्तेः साक्षात्कारः अस्ति। वेदान्तरीत्या अत्रापि आवरणभङ्गः प्रतीयते। भट्टनायकेन इत्थं भोज्यमानः भोगेन तादृशेन साक्षात्कारेण निजचित स्वभाव निर्वृत्ति विश्रांति रूपेण साक्षात्कारेण विषयीक्रियमाणः साधारणात्मा साधारणीकृतः रत्यादिः स्थायी भावः अस्ति। भट्टनायकेन काव्ये त्रयः व्यापाराः स्वीकृताः। तत्र अभिधा व्यापारस्तु प्रसिद्धः एव वर्तते, स सर्वत्र शास्त्रे भवति। काव्येपि अभिधया शकुन्तलादयः ये पदार्था भवन्ति ते शकुन्तलादि शब्दनिष्ठया अभिधया शकुन्तलात्वादि विशिष्ट धर्म संबद्धत्वेन बोध्यन्ते। तदनन्तरं भावकत्व व्यापारः आगच्छति। ते एव शकुन्तलादयः शब्दाः भावकत्व व्यापारेण तान् शकुन्तलादि पदार्थान् बोधयन्ति यत्र कान्तात्वनामकः स्त्रीत्वनामकः धर्मः साधारणः प्रतीयते। किंच भावकत्व व्यापारस्य ईश महिमा वर्तते यत् शकुन्तलादिषु रस विरोधी यत् ज्ञानं भवति इयम् अगम्या वर्तते, दुष्यन्तरमणी वर्तते। तो अगम्यात्व प्रकारक ज्ञानस्य प्रतिबंधः क्रियते। तो भावकत्व व्यापारेण रस प्रतीति प्रतिकूलायाः अगम्यात्व प्रकारक प्रतीतेः प्रतिबंधः भवति। एवं कांतात्वादि साधारण धर्मेण एते शकुन्तलादयः उपस्थाप्यन्ते। तदनन्तरं तृतीयः व्यापारः काव्ये वर्तते, तस्य नाम वर्तते भोजकत्वम्। भोजकत्व व्यापारस्य कार्यं वर्तते रजोगुणस्य तमोगुणस्य च अभिभवः, सत्वगुणस्य च उद्रेकः। सहृदयस्य अंतःकरणं भोजकत्व व्यापारेण सत्वगुण प्रधानं भवति। सत्वगुणः एव तत्र रजस्तमसि अभिभूय स्थिरः भवति। अतः अंतःकरणं सुखरूपेण परिणतं भवति। अतः सुखरूपस्य अंतःकरणस्य चैतन्येन सहृदयस्य आत्मना अभेदस्य ग्रहात् ज्ञानात् तादात्म्यस्य
अध्यासात् चैतन्ये प्रतिबिंबः भवति। चैतन्यम आत्मा विचारयति अहम सुखी अहम सुखम अनुभवामि। ईदृशः यह वर्तते साक्षात्कारः तेन अंतःकरणे विद्यमानाः रत्यादयः विषयीक्रियन्ते ते रसशब्देन उच्यन्ते। इत्थं काव्ये त्रयः व्यापाराः स्वीकृताः, किन्तु अभिनवगुप्तमतात् अत्र भेदः अस्ति। भावकत्व व्यापारः अधिकः कल्पितः। भावकत्व नामकः व्यापारः काव्ये अभिनवगुप्तेन न स्वीकृतः। अभिनवगुप्तेन व्यञ्जना व्यापारः स्वीकृतः अस्ति। स एव व्यञ्जना व्यापारः वस्तुतः भोजकत्व रूपेण कल्पितः वर्तते। आनन्दवर्धनेन यः व्यञ्जना व्यापारः स्वीकृतः स एव भट्टनायकेन भोजकत्व रूपेण स्वीकृतः। रसस्य भोगः नाम व्यक्तिः एव वर्तते। इत्थं यदा सूक्ष्मदृष्ट्या विचारयामः तदा किं भवति, अभिनवगुप्तमते भट्टनायकमते च ये रत्यादयः रसशब्देन उक्ताः ते रत्यादयः वस्तुतः सहृदयस्य सन्ति। सहृदयाः सामाजिकाः स्वकीयां रतिं स्वकीयान् रत्यादि भावान् आस्वादयन्ति। अतः सहृदयस्य स्थायी भावः रसः अस्ति इति अभिनवगुप्तस्य भट्टनायकस्य च मतेन सिद्धं भवति। अग्रे रसस्वरूप निरूपणे तृतीयं मतं वर्तते रसगंगाधरे, यत् नव्यमतम् इति नाम्ना प्रसिद्धं वर्तते। इदं नवीनं मतं वर्तते रसस्वरूप विषये। एतस्य मतस्य पूर्वं कस्मिंश्चिदपि ग्रन्थे नास्ति वर्णनम्। इदं मतं पंडितराजेन उद्भावितं। पंडितराजस्य इदं मतं वर्तते। अस्मिन् नव्यमते रसनिरूपणस्य प्रक्रिया वेदांत सिद्धान्तम् आश्रित्य स्वीकृता वर्तते। नव्यमते शकुंतला विषयक रतिः या वर्तते सा एव श्रृंगार रूपेण उच्यते। अर्थात काव्ये ये नायिकाः याः नायिकाः ये नायकाः वर्ण्यन्ते तद्गताः एव रत्यादयः भावाः रसशब्देन
वाच्याः। अत्र रसशब्दबोध्यत्वं शकुन्तलादि विषयक रत्यादीनामेव वर्तते, किन्तु अत्र एवम् अस्ति, सहृदयस्य आत्मनि शकुन्तला विषया रतिः प्रतीयते। यदा कश्चन सहृदयः अभिज्ञान शाकुन्तलं पश्यति तदा तत्र शकुन्तला विषया रतिः प्रतीयते, रतिः उत्पद्यते। सा शकुन्तला विषया रतिः सहृदये उत्पद्यमानाया वर्तते शकुन्तला विषया रतिः। सा रतिः अनिर्वचनीया उच्यते। सा एव रतिः श्रृंगाररसः। एवं सहृदयात्मनि उत्पद्यमानाः शकुन्तलादिनिष्ठाः ये रत्यादयः भावाः सन्ति, ये अनिर्वचनीयाः उच्यन्ते, ये लौकिकाः न सन्ति, ते एव नव्यमते रसशब्देन स्वीकृताः सन्ति। अतः अद्य नव्यमत संबद्धः ग्रन्थः प्रारभ्यते। तत्र अस्ति नव्यास्तु। तु इत्यनेन पूर्वमत द्वयात् अस्य नव्यमतस्य विशेषः भेदः द्योत्यते। पूर्वमते तु सहृदयस्यैव स्थायी भावः रसः उक्तः, किन्तु अत्र शकुन्तला विषया या दुष्यन्तादि रतिः वर्तते, सा दुष्यन्तादि रतिः एव श्रृंगार रसेन उच्यते। तु शब्देन एतदेव पूर्वमतद्वयात् वैशिष्ट्यं ध्वन्यते। तो नव्यास्तु इति नव्याः इति पदं वर्तते, तस्य अग्रिमेण ग्रन्थेन दूरतरेण सम्बन्धः अस्ति इत्याहुः। एतन्मध्ये नव्यमतस्य उल्लेखः वर्तते। तत्र प्रक्रिया एवं निरूप्यते। काव्ये अर्थात श्रव्य काव्ये कविः यः वर्तते स एव दुष्यन्तादि पदार्थान् शकुन्तलादि पदार्थान् च बोधयति। कविः शब्द माध्यमेन सहृदयान्तःकरणे शकुन्तलादीन् दुष्यन्तादीन् च प्रकाशयति, बोधयति। तो काव्ये कविना, नाट्ये नटेन च, नाट्ये नटः च भवति स एवं श्रव्य काव्ये कविः, दृश्य काव्ये नटश्च
विभावादीन प्रकाशयति बोधयति। विभावाः अनुभावाः व्यभिचारिणः ये सन्ति ते विभावादयः श्रव्य काव्ये कविना शब्देन उपस्थाप्यन्ते नाट्ये तु नटेन उपस्थाप्यन्ते प्रकाश्यन्ते। एवं सहृदयाः श्रव्य काव्य पठनेन विभावादीन शब्द माध्यमेन जानाति। नाट्यशालायां तु नटः एव तत्र विभावादीनां शकुन्तलादि विभावादीनां उपस्थापकः भवति। एवं यदा विभावानुभाव व्यभिचारिणः ज्ञायन्ते तदा दुष्यन्तादौ शकुन्तलां प्रति शकुन्तलादीन् प्रति या रतिः वर्तते अथवा रत्यादयः ये सन्ति तेषां ज्ञानं व्यञ्जना व्यापारेण भवति। इत्थं दुष्यन्तादौ नायके शकुन्तलादि विषयारतिः व्यञ्जना व्यापारेण गृह्यते। विभावानुभाव व्यभिचारिणस्तु कविना नटेन वा प्रकाश्यन्ते बोध्यन्ते। यदा विभावादयः ज्ञाताः भवन्ति तदा सहृदयः जानाति यत् अस्मिन् दुष्यन्ते शकुन्तलां प्रति रतिः अस्ति। यतो हि अयं दुष्यन्तः शकुन्तलां प्रति कटाक्षादि करोति, स्निग्धवचनं प्रयुङ्क्ते, अस्य रोमाञ्चः भवति। एवं दुष्यन्ते अनुभावाः ज्ञायन्ते। एवं व्यभिचारिणः अपि सूच्यन्ते लज्जादयः। शकुन्तलारूपः विभावः अपि तत्र उपस्थापितः भवत्येव। इत्थं विभावादि ज्ञानानन्तरं व्यञ्जनावृत्त्या शाब्दबोधः भवति सहृदयेषु। अयं दुष्यन्तः शकुन्तला विषयकरतिमान् वर्तते। तदुद्देश्य चेष्टादिमत्वात् अस्ति। तो व्यञ्जना व्यापारः यः वर्तते तेनैव सहृदयाः जानन्ति यत् दुष्यन्ते शकुन्तलां प्रति रतिः अस्ति। तत्र व्यञ्जकाः भवन्ति विभावादयः विभावानुभाव व्यभिचारिणः। अतएव उच्यते काव्ये नाट्ये च कविना नटेन च प्रकाशितेषु विभावादिषु। यदा विभावादयः प्रकाश्यन्ते तदा व्यञ्जना व्यापारेण दुष्यन्तादौ शकुन्तलादि रतौ गृहीतायां। व्यञ्जना व्यापारेण दुष्यन्तादौ नायके शकुन्तलादेः या अर्थात शकुन्तलादि विषया या रतिः वर्तते, शकुन्तलादीं प्रति या
रतिः वर्तते सा रतिः गृहीता भवति अर्थात ज्ञाता भवति। व्यंजना व्यापारेण सहृदयाः दुष्यन्तादौ शकुन्तला विषयां रतिं जानन्ति। यदा सहृदयाः दुष्यन्तादौ शकुन्तला विषयां रतिं व्यंजना व्यापारेण बोधन्ते जानन्ति तदनन्तरं किं भवति? तत्र सहृदयेषु सहृदयता भवति। तेषां हृदयं हि समानं भवति। वर्णनीयं यत् वस्तु वर्तते तन्मयं तेषां चित्तं भवति। तो सहृदयगता या वर्तते सहृदयता, तया सहृदयतया एकः भावना विशेषः सहृदयेषु प्रादुर्भवति। तेषाम् अन्तःकरणे भावना विशेषः प्रादुर्भवति। सहृदयता कारणं वर्तते भावना विशेषस्य। अयं भावना विशेषः यः वर्तते स भावना विशेषः दोषः उक्तः पंडितराजेन। सहृदयता कारणात् भावना विशेषः दोषः सहृदयेषु उत्पद्यते। यद्वशात् सहृदयाः जानन्ति यत् अहं दुष्यन्तः। भावना विशेष रूपात् दोषात् सहृदयेषु दुष्यन्तः उत्पद्यते। अहं दुष्यन्तः इति भवति ज्ञानम्। तो तत्र दुष्यन्तः यः भवति सहृदये स दुष्यन्तः कल्पितः वर्तते। तत्र दुष्यन्तत्वं यत् वर्तते तदपि कल्पितम् अस्ति। अतः भावना विशेष दोषस्य महिम्ना कल्पितेन दुष्यन्तत्वेन सहृदयस्य अन्तःकरणम् आच्छादितं भवति। सहृदयस्य अन्तःकरणम् आवृतं भवति कल्पित दुष्यन्तत्वेन। एवं सहृदये दुष्यन्तत्वम् उत्पन्नं, दुष्यन्तः उत्पन्नः। अतः तत्र सहृदयात्मनि शकुन्तला विषया रतिः अपि उत्पद्यते। सा उत्पन्ना रतिः अनिर्वचनीया भवति। अनिर्वचनीयः स पदार्थः उच्यते यः सन् असन् वा किमपि वक्तुं न शक्यते। यथा स्वप्ने कश्चित् अश्वं पश्यति तो अश्वस्य अनुभवः तत्र भवति। वेदांती मते विषय सद्भावं विना ज्ञानम् अनुभवः न भवति।
अतः स्वप्नकालिकः अश्वः तत्र उत्पद्यते। सोऽश्वः स्वप्नकाले अनुभूतः यः अश्वः स अनिर्वचनीयः उच्यते। यतो हि सोऽश्वः अस्ति इत्यपि वक्तुं न शक्यते, यतो हि जागरणे जाते स अश्वः नश्यति। स अश्वः न आसीत् इत्यपि वक्तुं न शक्यते, यतो हि स्वप्नदशायां तेन यस्वेन क्वचित् यात्रा कृता। एवं रज्जौ यः सर्पः उत्पद्यते स सर्पः अनिर्वचनीयः उच्यते। स सर्पः तत्र भवति, किंतु स सर्पः न सन अस्ति, विद्यमानः अस्ति नापि अविद्यमानः। प्रतिभास काले तस्य प्रतीतिः भवति, तो बिना अर्थम तो प्रतीतिः न भवति। अनेन रज्जौ सर्पः तत्र उत्पन्नः, किंतु पश्चात् बाधा भवति, अतः तस्य अभावः भवति। तत्सदसद्भ्यां निरूपयितुं यद वस्तु न शक्यते तद वस्तु अनिर्वचनीयम वेदांत मते उच्यते। तत्र सहृदये कल्पित दुष्यन्तत्वं भवति, तेन तस्य आत्मा अंतःकरणं कल्पित दुष्यन्तत्वेन आच्छादितं भवति। अतः तस्मिन् सहृदयात्मनि शकुन्तलादि विषयकरत्यादि उत्पद्यते। स अनिर्वचनीयः अस्ति, यतो हि यावत् भावना विशेष रूपः दोषः सहृदये भवति तावदेव शकुन्तला विषयकः रत्यादिः तत्र तिष्ठति। अयं शकुन्तला विषयक रत्यादिः कीदृशः भवति तर्हि उच्यते शुक्तिका शकले इव रजतखण्डः। शुक्तिका शकलं भवति, शुक्तिकायाः अंशः खण्डः भवति। तत्र शुक्तिका शकले रजतस्य उत्पत्तिः वेदान्तिभिः स्वीक्रियते, यतो हि विना अर्थम प्रतीतिः न भवति। तो इदं भ्रमात्मकं ज्ञानं यद् भवति तस्य भ्रमात्मक ज्ञानस्य विषयः यः रजतखण्डः वर्तते स तत्र सुक्तिकायाम् उत्पन्नः भवति। तत् कथम् उत्पन्नः भवति स रजतखण्डः तर्हि उच्यते तत्र रजत सुक्तौ सुक्तित्व प्रकारकम् अज्ञानं भवति। सुक्तिः सुक्तित्व रूपेण न ज्ञायते। तो सुक्तित्व प्रकारकं यत् वर्तते
अज्ञानम अविद्या अज्ञानम यदस्ति तदेव अज्ञानम रजत खंड रूपेण परिणतम भवति। यथा वेदांती मते अज्ञानस्यैव परिणामः अविद्यायाः एव परिणामः समग्रं जगत् उच्यते। अत्र सुक्तित्वस्य अज्ञानं यत् वर्तते सुक्तौ तत् रजत खंड रूपेण परिणतं भवति। अत्र दोषः कारणं भवति। सुक्तौ चाकचिक्य दोषः भवति। यथा चाकचिक्यं रजते भवति तथैव सुक्तौ अपि भवति। एवं तत्र संस्कारः यः वर्तते अन्यत्रानुभूतः यः भवति रजतखण्डः रजते अनुभूतं यत् वर्तते रजतत्वं तस्य संस्कारः यदा भवति तदा स संस्कारः सुक्तिनिष्ठ चाकचिक्य दर्शनेन उद्बुद्धः भवति। एवं उद्बुद्धः यः वर्तते रजतस्य संस्कारः तेन सह चाकचिक्यादि दोषेण सुक्तिगता या वर्तते अविद्या सा रजत रूपेण परिणता भवति। तथैव अत्र कल्पित भावना विशेष रूपः दोषः भवति सहृदये। भावना विशेष रूपः यः अयं दोषः स सहृदय निष्ठ सहृदयतया एव उल्लासितः जनितः भवति। भावना विशेष दोषस्य कारणं वर्तते सहृदयेषु विद्यमाना सहृदयता। एवं सहृदयस्य आत्मनि अज्ञानं वर्तते। अहं सहृदयः इत्यस्य ज्ञानं न भवति। अहं न दुष्यन्तः इति दुष्यन्तात् सहृदयस्य यः भेदः वर्तते तस्य भेदस्य अज्ञानं तत् सहृदये भवति। तद्दुष्यन्ता भेदाज्ञानं यत् वर्तते तेन अज्ञानेन अवच्छिन्ने विशिष्टे स्वात्मनि मने सहृदयात्मनि सुक्तिका सकले रजत खंडः इव समुत्पद्यमानः सम्यक रूपेण उत्पद्यमानः अनिर्वचनीयः सत्वेन असत्वेन च वक्तुम् अशक्यः साक्षीभाष्यः। साक्षीभाष्यस्य चर्चा पूर्वं कृता। साक्षिणा साक्षी रूपेण उदितेन साक्षी रूपिणा प्रमात्रा साक्षात् भाष्यः। यतो हि अंतःकरणस्यैव धर्मः तत्र शकुन्तला विषया रतिः भवति। सा शकुन्तला विषया रतिः या सहृदयस्य आत्मनि अंतःकरणे
उत्पद्यते सा अंतःकरण धर्मः अस्ति ते अंतःकरण धर्माः साक्षिणा एव भाष्यन्ते इति पूर्वम् उक्तम्। अतः स साक्षी भाष्यः भवति। अतः शकुन्तलादि विषयकः रत्यादिः एव अत्र नव्यमते रस शब्देन उच्यते। तदेव पंक्तिः अस्ति तादृशी। काव्ये नाट्ये च कविना नटेन च प्रकाशितेषु विभावादिषु बोधितेषु विभावादिषु व्यंजन व्यापारेण दुष्यंतादौ नायके शकुंतलादि रतौ शकुंतलादेह रतौ अर्थात शकुंतलादि विषयारतिः तस्यां गृहीतायां ज्ञातायां अनंतरं च शकुंतलादि विषयक रतेः ज्ञानात् अनंतरं सहृदयतोल्लासितस्य सहृदयतया उल्लासितः यः वर्तते भावना विशेष रूपः दोषः त भावना विशेष रूपस्य दोषस्य महिम्ना कल्पित दुष्यंतत्वेन तो कल्पित दुष्यंतत्वावच्छादिते कल्पित दुष्यंतत्वेन आवृते स्वात्मनि स्वात्मनि सहृदयात्मनि सहृदयस्य अंतःकरणे कीदृशे स्वात्मनि तो अज्ञानावच्छिन्ने अज्ञानम यत् वर्तते स्वात्मत्वस्य अज्ञानम सहृदयत्वस्य अज्ञानम वर्तते अर्थात दुष्यंतेन सह सहृदयस्य यः भेदः वर्तते तस्य भेदस्य यत् अज्ञानं वर्तते तेन भेदाज्ञानेन अवच्छिन्ने सहृदयात्मनि शुक्तिका शकल इव रजत खण्डः समुत्पद्यमानः अनिर्वचनीयः साक्षी भाष्य शकुंतलादि विषयक रत्यादि एव रसः। इत्थं पंडित राजेन उच्यते शकुंतलादि विषया रतिः एव सहृदयस्य आत्मनि उत्पद्यते। तत्र सहृदयस्य आत्मनि अर्थात सहृदयस्य अंतःकरणे या वर्तते दुष्यन्तस्य भेदस्य अविद्या अज्ञानम तदेव अज्ञानम भावना विशेष रूप दोषस्य साहाय्येन शकुंतला विषयक रति रूपेण परिणतं भवति तदेव अज्ञानम। इत्थं सहृदयगतः यः शकुंतलादि विषयकः रत्यादि भावः अस्ति स वर्तते अनिर्वचनीयः किंतु सहृदयेन पूर्वं यः दुष्यंतादौ शकुंतला विषयारतिः ज्ञाता शकुंतलादि विषयः रत्यादि भावः यः ज्ञातः स भावः अनिर्वचनीयः नास्ति स तु व्यंजनया तत्र बोध्यते। अतः काव्य पठनात् अनन्तरं नटस्य अभिनय दर्शनात् अनन्तरं दुष्यंतादौ यः शकुंतलादि विषयकः रत्यादि भावः व्यंजनया ज्ञायते स तु लौकिकः वर्तते व्यावहारिकः वर्तते किंतु भावना विशेष दोषस्य महिम्ना
सहृदयस्य आत्मनि विद्यमानाया अविद्या विद्यमानं यत् अज्ञानं तद अज्ञानं यत् रतिरूपेण परिणमते अतः अज्ञानस्य सृष्टिः या वर्तते रतिः अज्ञानस्य सृष्टयः या रत्यादयः भावाः सन्ति ते तु अनिर्वचनीयाः सन्ति ते लोकोत्तराः सन्ति। इत्थं सहृदये उत्पन्नः शकुन्तलादि विषयः अनिर्वचनीयः साक्षी भाष्यः यः वर्तते रत्यादि भावः स एव रसः अस्ति। तो शकुन्तलादि विषयक रत्यादि ही एव रसः अस्ति, न तो सहृदयस्य साधारणीकृतः रत्यादि रूपः भावः रसः यस्य विषये पूर्वं मतद्वये प्रतिपादितम् अस्ति। तो अयं सहृदये उत्पन्नः यः वर्तते शकुन्तलादि विषयकः रत्यादि भावः स तावदेव तिष्ठति यावत् सहृदयेषु भावना विशेष रूपः दोषः भवति। तो अयं शकुन्तलादि विषयक रत्यादि यः अनिर्वचनीयः सहृदयगतः स दोष विशेषस्य कार्यः अस्ति, दोष विशेषेण जन्यः भवति। और दोष विशेषः यदा अयम् अपसृतः भवति तदा नष्टः भवति, तदा शकुन्तलादि विषयक रत्यादि भावः अपि सहृदये नष्टः भवति। यथा सुक्तित्वस्य अज्ञानं यावत् भवति तावदेव तत्र सुक्तिकायां रजतखण्डः भवति। यदा तु सुक्तित्वेन सुक्तिः यदा ज्ञायते अरे इयं तु सुक्तिः वर्तते तदा तु अज्ञानं नष्टं भवति। तो अज्ञानं यत् वर्तते अविद्या या वर्तते उपादान कारणम् अस्ति सा एव नष्टा भवति। अविद्या अज्ञानं नष्टं भवति तर्हि तत्र विद्यमानः रजतखण्डः अपि नष्टः भवति। तो सुक्तिकायां रजतखण्डः यः वर्तते स रजतखण्डः अविद्योपादानकः वर्तते, अविद्या तस्य उपादानं वर्तते। यदा अविद्या नश्यति तदा नश्यति। तथैव अत्र भावना विशेष रूपः दोषः यदा व्यपगतः भवति नष्टः भवति तदा सहृदयगताः शकुन्तलादि विषयक रत्यादयः अपि ये अनिर्वचनीयाः सन्ति ते नष्टाः भवन्ति। तदेव उच्यते अयं च कार्यः दोष विशेषस्य। तो भावना विशेष रूप दोषस्य अयं कार्यः अस्ति। नास्यश्च तन्नाशस्य, तस्य नाशस्य अर्थात भावना विशेष रूपस्य दोषस्य यः नाशः वर्तते तेन नाशेन अयं शकुन्तलादि विषयक रत्यादिः अनिर्वचनीयः यः वर्तते स नाश्यः भवति। एवं यदा सहृदये शकुन्तलादि विषया रतिः उत्पद्यते, अनिर्वचनीया सा यदा रतिः उत्पद्यते तदनन्तरं सहृदयः लोकोत्तरम् आनन्दम् अनुभवति। तो एवं रत्यादेः उत्पत्तेः अनन्तरं यः आनन्दः जायते तेन आनन्देन सह रत्यादेः
यदा भेदः न स्वीक्रियते, भेदः न ज्ञायते, तो भेदाग्रहः भवति, तदा रत्यादयः अपि तत्र आनन्दरूपाः उच्यन्ते। अतएव उच्यते रसः आनन्दरूपः। तदेव अग्रे उच्यते स्वोत्तरभाविना। स्वशब्देन अत्र सहृदयगतः अनिर्वचनीयः शकुन्तलादि विषयकरत्यादि भावः ग्राह्यः। तस्मात् अनिर्वचनीय रत्यादि भावात् उत्तर कालम यह भवति, तेन सोत्तर भाविना लोकोत्तराह्लादेन, लोकोत्तरः एकः कश्चन आह्लादः जन्यते सहृदये, तेन आह्लादेन भेदाग्रहात्, रत्यादेः भेदस्य अज्ञानात्, रत्यादिः सुख व्यपदेश्यो भवति। सुखपदेनापि एते रत्यादयः व्यपदेश्याः व्यवहाराः, सुखपदेनापि व्यपदेश्याः व्यवहार्याः भवन्ति। यदा अनिर्वचनीया एते रत्यादयः भावाः यदा सहृदयात्मनि जायन्ते, तदनन्तरं यः आनन्दः भवति, तेन आनन्देन सह रत्यादीनाम् येषाम् अभेदः यदा स्वीक्रियते, तदा रत्यादयः अपि सुखशब्देन वक्तुं शक्यन्ते। अतएव रसस्य सुखरूपता अस्ति। तो सुख पदव्यपदेश्यो भवति। एवं रसः यः वर्तते, स रसः व्यङ्ग्यः अपि काव्यशास्त्रे उच्यते। अत्र रस पदार्थस्तु वर्तते अनिर्वचनीय रत्यादिः। तो अनिर्वचनीय रत्यादिः अस्ति रस पदार्थः। स व्यङ्ग्यः कथं वर्तते, व्यञ्जना व्यापारेण वेद्यः कथं वर्तते, तर्हि उच्यते कि सहृदयः पूर्वं विभावादिभिः दुष्यन्तादि गतान् रत्यादि भावान् व्यञ्जनया जानन्ति, सहृदयः जानाति। अतः वास्तव दुष्यन्तादि गतः जः रत्यादि भावः वर्तते, स वर्तते व्यङ्ग्यः। किन्तु सहृदये उत्पन्नः जः अनिर्वचनीयः रत्यादि भावः, स व्यञ्जना बोध्यः नास्ति, स व्यङ्ग्यः नास्ति। किन्तु वास्तव दुष्यन्तादि निष्ठ रत्यादि भावेन अनिर्वचनीय रत्यादेः भेदः यदा न गृह्यते, तदा रसोपि व्यङ्ग्यः उच्यते। एवं च लौकिक रत्यादिना व्यङ्ग्येन लौकिक रत्यादिना भेदस्य अग्रहात् अनिर्वचनीयः यः वर्तते, सहृदयगतः रत्यादि भावरूपः रसः, सोऽपि व्यङ्ग्यः उच्यते। तदेव उच्यते स्वपूर्वोपस्थितेन, स्व इत्यनेन ग्राह्यः सहृदयनिष्ठः रत्यादिः, तेन सहृदय निष्ठात् रत्यादेः, स्वस्मात् सहृदयनिष्ठ रत्यादेः
पूर्वम उपस्थितेन माने पूर्वम सहृदयस्य बुद्धौ उपस्थितेन स्मृतेन ज्ञातेन रत्यादिना तदग्रहात् माने तस्य भेदस्य अग्रहात् यद्यपि वास्तव दुष्यन्तगतः रत्यादिः भिन्नः अस्ति सहृदयगतः रत्यादिः अनिर्वचनीयः रत्यादिः भिन्नः वर्तते किन्तु भेदस्य अग्रहात् एवं च एकत्वाध्यवसायः भवति एकत्वनिश्चयः भवति दुष्यंत निष्ठा वास्तव दुष्यंत निष्ठा जा रति ही अस्ति तत्र रतित्व नामकः धर्मः रतित्व जाति ही अस्ति एवं सहृदयगतः यह शकुन्तलादि विषयकः रतिः विषया या रतिः वर्तते तत्रापि रतित्वं वर्तते यद्यपि भेदः अस्ति सहृदयगता रतिः अनिर्वचनीया अस्ति प्रातिभासिकी वर्तते किंतु दुष्यन्तगता या रतिः वर्तते शकुन्तला विषया रतिः या दुष्यन्ते वर्तते सा तु व्यावहारिकी अस्ति तद्वयोः भेदस्तु अस्ति किंतु उभयत्र एकः धर्मः वर्तते रतित्वम् तो रतित्वेन एकत्वस्य निश्चयः भवति एवं व्यावहारिक दुष्यन्तगत रतौ यत रतित्वं तदेव प्रातिभासिक दुष्यन्तः यः वर्तते सहृदयः तद्गत शकुन्तला विषया रतिः या वर्तते तत्रापि रतित्वं तो रतित्वेन एकत्वस्य अध्यवसायः भवति एवं च भेदस्य अग्रहः भवति अतः यथा व्यावहारिक दुष्यंत निष्ठा रतिः व्यंग्या उच्यते व्यंजनावृत्ति बोध्या उच्यते तथैव सहृदयगताया अनिर्वचनीया रतिः अस्ति सापि व्यंग्या उच्यते एवं सहृदयगतः रत्यादिः वर्णनीयः नास्ति अयं रत्यादिः सन अस्ति असन अस्ति इति वक्तुं न शक्यते किंतु वास्तव दुष्यन्तादिगतः यः रत्यादिः वर्तते स तु वर्णनीयः अस्ति सत्त्वेन कदाचित् असत्त्वेन च वक्तुं शक्यते कि इदानीं व्यावहारिकः दुष्यन्तः यः आसीत् व्यावहारिकः दुष्यन्तः रत्यादिमान् अस्ति इदानीं रत्यादिमान् नास्ति इदानीम् उत्साहादिमान् वर्तते इति लौकिकी या वर्तते व्यावहारिकी या रतिः अस्ति रत्यादयः भावाः सन्ति ते वर्णनीयाः सन्ति वचनीयाः सन्ति किंतु रसपदेन वाच्यः यः वर्तते यत्र सहृदयगतः अनिर्वचनीयः रत्यादिः स वर्णनीयः नास्ति किंतु उभयोः अभेदाध्यवसायेन रसपदवाच्यः सहृदयगतः अनिर्वचनीयः रत्यादिः अपि व्यंग्यः उच्यते वर्णनीयश्च उच्यते तदेव उक्तं स्वपूर्वोपस्थितेन रत्यादिना तदग्रहात् तस्य भेदस्य अग्रहात् और तदरतित्वेन तेन रतित्वेन जात्या रतित्व रूप प्रजात्या
एकत्वाध्यवसानात् वा अथवा द्वयोः रत्योः एकत्वस्य निश्चयात् व्यङ्ग्यः वर्णनीयश्च स रसः उच्यते इति नव्यमतस्य निष्कर्षः वर्तते।